श्री शीतला देवी अष्टकम्। अस्य श्री शीतला स्तोत्रस्य महादेव ऋषिः अनुष्टुप् छन्दः। शीतला देवता लक्ष्मीर्बीजं भवानी शक्तिः सर्वविस्फोटकनि वृत्त्यर्थे जपे विनियोगः। ईश्वर उवाच वन्देऽहं शीतलां देवीं ससभस्तां दिगम्बरां मार्जनीकलशोपेतां शूर्पालङ्कृतमस्तकं। वन्देऽहं शीतलां देवीं सर्वरोगभयापहां यमासाद्य निवर्तेत विस्फोटकभयं महत्। शीतले शीतले चेतियो ब्रूयादाह पीडितः विस्फोटकभयं घोरं क्षिप्रं तस्य प्रणश्यति। यस्वात् मुदकमध्ये तु ध्यात्वा सम्पूजयेन्नरः विस्फोटकभयं घोरं गृहे तस्य न जायते। शीतले ज्वरदग्धस्य पूतिगन्धयुतस्य च प्रणष्टचक्षुषः पुसस्त्वा माहुजीवनौषधम्। शीतले तनुजान् रोगान् नृणां हरसि दुस्यजान् विस्फोटकविदीर्णानां त्वामेकामृतवर्षिणी। गलगण्डग्रहारोगा ये चान्ये दारुणा नृणां त्वदनुध्यानमात्रेण शीतले यान्ति संक्षयम्। न मन्त्रो नौषधं तस्य पापरोगस्य विद्यते। त्वामेकां शीतले दात्रीं नान्यां पश्यामि देवतां। मृणालतं तु सुदर्शीं नाभिहन्मध्ये संस्थितां। यस्त्वां सञ्चिदं ये देवी तस्य मृत्युर्न जायते। अष्टकं शीतला देव्या यो नरः प्रपठेत् सदा विस्फोटकभयं घोरं गृहे तस्य न जायते। श्रोतव्यं पठितव्यं च श्रद्धाभक्तिसमन्वितैः उपसर्गविनाशाय परं स्वतन्त्यनं महत्। शीतले त्वं जगन्माता शीतले त्वं जगत्पिता शीतले त्वं जगद्धात्री शीतलायै नमो नमः। रासभोर्गर्दभश्चैव करो वैशाखनन्दनः शीतला वाहनश्चैव दूर्वाखं धनि कृतन्नः। एतानि करनामानि शीतलाग्रे तु यः पठेत् तस्य गेहे शिशूनां च शीतलारुड् न जायते। श्री शीतलाष्टकं वेदं न देयं यस्य कस्यचित् दातव्यं च सदा तस्मै श्रद्धा भक्ति उदाययै इति श्री स्कन्दपुराणे शीतलाष्टकम्।